हरिः ओम् यत्नेन यज्ञमयदन्तदेवास्थानि धर्माणि व्रतमान्य सन्नात्तेहनागं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः ॐ राजाधिराजाय प्रसह्यसाहिने नमो वयं वै श्रवणाय कुर्महे समेव कामाः कामकामाय मह्यं कामेश्वरूपै श्रवणादरातु कुबेराय वै श्रवणाय महाराजाय नमः हरिः ओम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् हरिः ओम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हरिः ओम् महालक्ष्मे च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् हरिः ओम् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् हरिः ओम् कात्यायन्यै च विद्महे कन्याकुमार्यै च धीमहि तन्नो दुर्गे प्रचोदयात् हरिः ओम् दशरथात्मजाय विद्महे सीतावल्लभाय धीमहि तन्नो श्रीरामः प्रचोदयात् हरिः ओम् नन्दनन्दनाय विद्महे यशोदावत्सलाय धीमहि तन्नो श्रीकृष्णः प्रचोदयात् सेवन्दिकामकुलजां फटवाटलाब्जै पुण्यागदाधिकरवीररसारपुष्पैः बिल्लप्रबालतुलसीधरमञ्जरीभिः त्वां पूजयामि जगदीश्वर मे प्रसीद नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्त्वा गृहाण परमेश्वरः दिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि भगवते श्री राधाकृष्णचन्द्र परब्रह्मणे नमः ओम बोलिए भागवत महापुराण की राधा कृष्ण भगवान की कांके बिहारी लाल की उमापति महादेव की दुर्गे मैया की वेद माता गायत्री की सर्वश्री आशुतोषी महाराज की धर्म की अधर्म का प्राणियों में विश्व का कल्याण हो गौ माता की जयकारा वीर बजरंगी का